श्रीशनिबाधाविमोचन शबरीश्वराष्टकं शनिबाधाविनाशाय घोरसन्तापहारिणे कानकालयवासाय भूतनाथाय ते नमः दारिद्रजातान् रोगतीन् बुद्धिमान्द्यादिसङ्कटान् क्षिप्रं नासाय हे देवा शनिबाधा भूतबाधामहादुःख मध्यवर्तिनमी समां पालय त्वं महाबाहो सर्वदुःखविनाशक अवाच्यानि महादुःखान् यमेयानि निरन्तरं सम्भवन्ति दुरन्तानि तानि नाशय मे प्रभो मायामोहान्यनन्तानि सर्वाणि करुणाकर दूरी कुरु सदा भक्त हृदयानन्ददायक अनेकजन्मसम्भूतान् तापपापान् गुहेश्वर चूर्णे कुरु कृपा सिन्धो सिन्धुजाकान्तसन्तते उन्मत्तोद्भूतसन्तापकान्कृपान्महेश्वर हस्तावलम्बदत्वं मां रक्षरक्षशनैश्चर देहि मे बुद्धिवैशिष्ट्यं देहि मे नित्ययौवनं देहि मे परमानन्दं देवदेवजगत्पते शनिबाधाविनाशाय घोरसन्तापहारिणे कानकालयवासाय भूतनाथाय ते नमः दारिद्रजातान् रोगतीन् बुद्धिमान्द्यादिसङ्कटान् क्षिप्रं नासाय हे देवा शनिबाधाविनाशक महादुःख मध्यवर्तिनमी समां पालय त्वं महाबाहो सर्वदुःखविनाशक अवाच्यानि महादुःखान् यमेयानि निरन्तरं सम्भवन्ति दुरन्तानि तानि नाशय मे प्रभो मायामोहान्यनन्तानि सर्वाणि करुणाकर दूरीकुरु सदा भक्त हृदयानन्ददायक अनेकजन्मसम्भूतान् तापपापान् गुहेश्वर चूर्णीकुरु कृपा सिन्धो सिन्धुजाकान्तसन्तते उन्मत्तोद्भूतसन्ताप महेश्वर हस्तावलम्बदत्वं मां रक्षरक्षशनैश्चर देहि मे बुद्धिवैशिष्ट्यं देहि मे नित्ययौवनं देहि मे परमानन्दं विनासाय शनिबाधाविनाशाय घोरसन्तापहारिणे कनकालयवासाय भूतनाथाय ते नमः दारिद्रजातान् रोगतीन् बुद्धिमान्द्यादिसङ्कटान् क्षिप्रं नासाय हे देवा शनिबाधाविनाशक भूतबाधा भूतबाधामहादुःख मध्यवर्तिनमी स पालयत्वं पालय त्वं महाबाहो सर्वदुःखविनाशक अवाच्यानि महादुःखान् यमेयानि निरन्तरं सम्भवन्ति दुरन्तानि तानि नाशय मे प्रभो मायामोहान्यनन्तानि सर्वाणि करुणाकर दूरीकुरु सदा भक्त हृदयानन्ददायका अनेकजन्मसम्भूतान् तापपापान् गुहेश्वर चूर्णीकुरु कृपा सिन्धो सिन्धुजाकान्तसन्तते उन्मत्तोद्भूतसन्तापकान्कृपान्महेश्वर हस्तावलम्बदत्वं मां रक्षरक्षशनैश्चर देहि बुद्धि बुद्धिवैशिष्टम देहि मे नियौव देव देहि मे परम देवगत्पते शनिबाधाशा घोरसंतापारिणे कानकालयवाय भूतनाथा ते भूतनाथायते नमः रो रोगतिन बुद्धिमान्द्यादिसङ्कटान् क्षिप्रं नासाय हे देवा शनिबाधा विनाशक भूतबाधामहादुःख मध्यवर्तिनमी स मां पालय त्वं महाबाहो सर्वदुःखविनाशक अवाच्यानि महादुःखान् यमेयानि निरन्तरम् संभवन्ति दुरन्तानि तानि नाशय मे प्रभो मायामोहान्यनन्तानि सर्वाणि करुणाकर दूरीकुरु सदा भक्त हृदयानन्ददायक अनेकजन्मसम्भूतान् तापपापान् गुहेश्वर चूर्णीकुरु कृपा सिन्धो सिन्धुजाकान्तसन्तते उन्मत्तोद्भूतसन्ताप कान्कृपान्महेश्वर हस्तावलम्बदत्वं मां रक्षरक्षशनैश्चर देहि मे वैशिष्ट्यं देहि मे नित्ययौवनम् देहि मे परमानन्दं देवदेवजगत्पते शनिबाधाविनाशाय घोरसन्तापहारिणे कनकालयवासाय भूतनाथाय ते नमः दारिद्र्यजातान् रोगतीन् बुद्धिमान्द्यादिसङ्कटान् क्षिप्रं नासाय हे देवा शनिबाधा विनाशक भूतबाधामहादुःख मध्यवर्तिनमी समां पालय त्वं महाबाहो सर्वदुःखविनाशक अवाच्यानि महादुःखान् यमेयानि निरन्तरं सम्भवन्ति दुरन्तानि तानि नाशय मे प्रभो मायामोहान्यनन्तानि सर्वाणि करुणाकर दूरी कुरु सदा भक्त हृदयानन्ददायक अनेकजन्मसम्भूतान् तापपापान गुहेश्वर चूर्णे कुरु कृपा सिन्धो सिन्धुजाकान्तसन्तते महेश्वर हस्तावलम्बदत्वं मां रक्षरक्षशनैश्चर देहि मे बुद्धिवैशिष्ट्यं देहि मे नित्ययौवनं देहि मे परमानन्दं देवदेवजगत्पते शनिबाधाविनाशाय घोरसन्तापहारिणे कानकालयवासाय भूतनाथाय ते नमः दारिद्रजातान् रोगतीन् बुद्धिमान्द्यादिसङ्कटान् क्षिप्रं नासाय हे देवा शनिबाधा विनाशक भूतबाधामहादुःख मध्यवर्तिनमी समां पालय त्वं महाबाहो सर्वदुःखविनाशक अवाच्यानि महादुःखान् यमेयानि निरन्तरं सम्भवन्ति दुरन्तानि तानि नाशय मे प्रभो मायामोहान्यनन्तानि सर्वाणि करुणाकर दूरी कुरु सदा भक्त हृदयानन्ददायक अनेकजन्मसम्भूतान् तापपान् गुहेश्वर चूर्णीकुरु कृपा सिन्धो सिन्धुजाकान्तसन्तते उन्मत्तोद्भूतसन्ताप कान्कृपान्महेश्वर हस्तावलम्बदत्वं मां रक्षरक्षशनैश्चर देहि मे बुद्धिवैशिष्ट्यं देहि मे नित्ययौवनं देहि मे परमानन्दं विनासाय शनिबाधाविनाशाय घोरसन्तापहारिणे कनकालयवासाय भूतनाथाय ते नमः दारिद्रजातान् रोगतीन् बुद्धिमान्द्यादिसङ्कटान् क्षिप्रं नासाय हे देवा शनिबाधा विनाशक भूतबाधामहादुःख मध्यवर्तिनमी स पालयत्वं पालय त्वं महाबाहो सर्वदुःखविनाशक अवाच्यानि महादुःखान् यमेयानि निरन्तरं सम्भवन्ति दुरन्तानि तानि नाशय मे प्रभो मायामोहान् सर्वाणि करुणाकर दूरी कुरु सदा भक्त हृदयानन्ददायका अनेकजन्मसम्भूतान् तापपापान् गुहेश्वर चूर्णीकुरु कृपा सिन्धो सिन्धुजाकान्तसन्तते महेश्वर हस्तावलम्बदत्वं मां रक्ष रक्षसनैश्चर देहि मे बुद्धिवैशिष्ट्यं देहि मे नित्ययौवनं देहि मे परमानन्दं विनासाय, शनिबाधाविनाशाय घोरसन्तापहारिणे कानकालयवासाय भूतनाथाय ते नमः दारिद्रजातान् रोगतीन् बुद्धिमान्द्यादिसङ्कटान् क्षिप्रं नासाय हे देवा शनिबाधा विनाशक भूतबाधामहादुःख मध्यवर्तिनमी स मां पालय त्वं महाबाहो सर्वदुःखविनाशक अवाच्यानि महादुःखान् यमेयानि निरन्तरम् संभवन्ति दुरन्तानि तानि नाशय मे प्रभो मायामोहान्यनन्तानि सर्वाणि करुणाकर दूरीकुरु सदा भक्त हृदयानन्ददायक अनेकजन्मसम्भूतान् तापपापान् गुहेश्वर कुरु कृपा सिन्धो सिन्धुजाकान्तसन्तते उन्मत्तोद्भूतसन्ताप कान्कृपान्महेश्वर हस्तावलम्बदत्वं मां रक्षरक्षशनैश्चर देहि मे वैशिष्ट्यं देहि मे नित्ययौवनम् देहि मे परमानन्दं देवदेवजगत्पते शनिबाधाविनाशाय घोरसन्तापहारिणे कनकालयवासाय भूतनाथाय ते नमः दारिद्र्यजातान् रोगतीन् बुद्धिमान्द्यादिसङ्कटान् क्षिप्रं नासाय हे देवा शनिबाधा विनाशक भूतबाधामहादुःख मध्यवर्तिनमी समां पालय त्वं महाबाहो सर्वदुःखविनाशक अवाच्यानि महादुःखान् यमेयानि निरन्तरं सम्भवन्ति दुरन्तानि तानि नाशय मे प्रभो मायामोहान्यनन्तानि सर्वाणि करुणाकर दूरी कुरु सदा भक्त हृदयानन्ददायक अनेकजन्मसम्भूतान् तापपापान गुहेश्वर चूर्णे कुरु कृपा सिन्धो सिन्धुजाकान्तसन्तते उन्मत्तोद्भूतसन्तापकान्कृपान्महेश्वर हस्तावलम्बदत्वं मां रक्षरक्षशनैश्चर देहि मे बुद्धिवैशिष्ट्यं देहि मे नित्ययौवनं देहि मे परमानन्दं देवदेवजगत्पते शनिबाधाविनाशाय घोरसन्तापहारिणे कानकालयवासाय भूतनाथाय ते नमः दारिद्रजातान् रोगतीन् बुद्धिमान्द्यादिसङ्कटान् क्षिप्रं नासाय हे देवा शनिबाधा विनाशक महादुःख मध्यवर्तिनमी समां पालय त्वं महाबाहो सर्वदुःखविनाशक अवाच्यानि महादुःखान् यमेयानि निरन्तरं सम्भवन्ति दुरन्तानि तानि नाशय मे प्रभो मायामोहान्यनन्तानि सर्वाणि करुणाकर दूरी कुरु सदा भक्त हृदयानन्ददायक अनेकजन्मसम्भूतान् तापपापान् गुहेश्वर चूर्णीकुरु कृपा सिन्धो सिन्धुजाकान्तसन्तते उन्मत्तोद्भूतसन्ताप कान्कृपान्महेश्वर हस्तावलम्बदत्वं मां रक्षरक्षशनैश्चर देहि मे बुद्धिवैशिष्ट्यं देहि मे नित्ययौवनं देहि मे परमानन्दं विनासाय शनिबाधाविनाशाय घोरसन्तापहारिणे कानकालयवासाय भूतनाथाय ते नमः दारिद्रजातान् रोगतीन् बुद्धिमान्द्यादिसङ्कटान् क्षिप्रं नासाय हे देवा शनिबाधा विनाशक भूतबाधा महादुःख मध्यवर्तिनमी स पालय त्वं महाबाहो सर्वदुःखविनाशक अवाच्यानि महादुःखान् यमेयानि निरन्तरं सम्भवन्ति दुरन्तानि तानि नाशय मे प्रभो मायामोहान् सर्वाणि करुणाकर दूरी कुरु सदा भक्त हृदयानन्ददायका अनेकजन्मसम्भूतान् तापपापान् गुहेश्वर चूर्णीकुरु कृपा सिन्धो सिन्धुजाकान्तसन्तते उन्मत्तोद्भूतसन्तापकान्कृपान्महेश्वर हस्तावलम्बदत्वं रक्ष रक्षरक्षशनैश्चर देहि में बुद्धि वैशिष्ट्यम दे में यौवनम दे मेंनंदम जगत्पते श्री शनि विमोचन सबरी स्वराष्टक संपूर्णम दर्शकों शनिवार के दिन इस स्तोत्र के ग्यारह पाठ करने से शनि बाधा नहीं सताती आप इसके नित्य पाठ करें यदि हमारे चैनल में नए हैं तो चैनल को भी सब्सक्राइब करें शेयर करें लाइक करें मिलते हैं एक और वीडियो में जय श्री राम